ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अच्सन्धिप्रकरणे भवामः। अच्सन्धौ अपि प्रकृतिभावः पठ्यमानः वर्तते। अच्सन्धिप्रकरणस्यास्य पञ्चपञ्चाशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः प्रत्यभिवादे शूद्रे इति सूत्रस्थः विचारः पठितः। तत्र अभिवादनवाक्यम् अभिवादये देवदत्तोऽहं तत्र भोः इत्यपि प्रयोक्तुं शक्यते इति अस्माभिः स्मृत्यादीनां प्रमाणानाम् आधारेण व्याख्यायां पठितम्। प्रत्यभिवादवाक्यम् आयुष्मान् भव देवदत्ता इति तत्र प्रत्यभिवादवाक्ये वाक्यान्ते अन्तिमं यत्पदं तस्य टेः प्लुतस्य तस्य टेः प्लुतः भवति। तत्र प्लुतानन्तरम् अ इति उच्चार्यमिति स्मृत्यनुसारं ज्ञातं, परन्तु तद् अ इति उच्चारणं विना एव मूले तत्र उदाहरणं प्रदत्तं वर्तते। उच्चारणं विना अथवा लेखनं विना एव मूले उदाहरणं प्रदत्तं वर्तते। सः उच्चारणस्थः एव विषयः इति कृत्वा मूले न लिखितं स्यात्। नाम प्लुतविधानस्य तत्र समग्रा रीतिः शास्त्रीया आपस्तम्भसूत्रं पुरस्कृत्य स्मृतिग्रन्थञ्च पुरस्कृत्य एव तत्र ज्ञातुं शक्यते इति अस्माभिः दृष्टं। तत्रैव भाष्ये उक्तस्य अशूद्रस्त्र्यसूयकेष्विति वक्तव्यम् इति वार्तिकस्य तत्र स्त्रीविषयकः यः निषेधः उक्तः तस्मिन् वार्तिके तस्य विषयस्य अस्माभिः स्त्रियान् इति वार्तिकद्वारा पठनं कृतं, ज्ञानं कृतं। नाम स्त्रियां तु प्लुतः न भवति। तत्र अभिवादये गार्ग्यहम् इति यदि उच्यते तर्हि तस्याः तत्र आयुष्मती भवगार्गी इत्येव सम्बोधनं भवति। वयं जानीमः यत् नदीवत् गार्गी इति शब्दस्यापि रूपाणि भवन्ति। अतः गार्गी इति शब्दस्य षष्ठीविभक्तेः एकवचने क्षन्तव्यः सम्बोधनस्य एकवचने अर्थात् सम्बोधनप्रथमायाः एकवचने तत्र गार्गी इति रूपं भवति। ततश्च तत्र भाष्यग्रन्थस्य सिद्धान्तं पुरस्कृत्य या पङ्क्तिः मूले लिखिता वर्तते ग्रन्थकारेण सा पङ्क्तिः अपि पठिता। सा का नाम नामगोत्रञ्च यत्र प्रत्यभिवादवाक्यान्ते प्रयुज्यते तत्रैव प्लुत इष्यते इति। नेह आयुष्मान् एधि नाम नाम्नः अन्ते एव यः टिभागः तस्यैव प्लुतः भवति। एवं गोत्रस्य अन्ते यः टिभागः तस्य एव प्लुतः भवति। आयुष्मान् एधि इत्यत्र एधि इति यत् क्रियापदं वर्तते तत्र तु प्लुतः न भवति। कुतः? एधि इति न तु नाम वर्तते न च गोत्रं वर्तते इति
पठित्वा ततः परम् अस्माभिः वार्तिकम् आरब्धं भो राजन्यविषान्वेति वाच्यम् इति। तस्य च अर्थः अपि पठितः। भोस् इति शब्दस्य राजन्य अर्थात् क्षत्रियवाचकस्य शब्दस्य विट् अर्थात् वैश्यवाचकस्य शब्दस्य च तत्र टेः प्लुतः भवति। तयोः नाम्नः टेः प्लुतः भवति। एवं खलु। तत्र इदं वार्तिकम् उभयत्र विभाषा भवति, नाम प्राप्ता प्राप्तविभाषा भवति इति अपि अस्माभिः व्याख्यायां पठितम्। गतपाठस्य अन्तिमा पङ्क्तिः अस्मिन्नेव विषये आसीत्। भवन्तः पश्यन्तु, भोसशब्दस्य अप्राप्ते इतरयोस्तु नामत्वात् प्राप्ते विभाषेयं नाम एषा विभाषा भवति इति। समीचीनम्। इति एतावान् भागः अस्य सूत्रस्य अस्य वार्तिकस्य च अस्माभिः गतपाठे पठितः। अधुना तावत् तत्र अग्रिमस्य पाठस्य आरम्भः भवति। अच्सन्धिप्रकरणस्य 56 पाठः इदानीम् अग्रे आरभ्यते, अथवा 56तमः पाठः। किं कथयति व्याख्याता पश्यन्तु। पाठस्य अन्ते तत्र वार्तिकस्य अर्थः उक्तः, एषा उभयत्र विभाषा अस्ति इत्यपि उक्तं। ततः अग्रे पङ्क्तिं पश्यन्तु। तत्र भोसशब्दे यथा नाम उदाहरति। आयुष्मान् एधि भोः इति। आयुष्मान् एधि देवदत्ता भोः इति भाष्यम्। खलु। तत्र मूले उदाहृतं वर्तते। पश्यन्तु, आयुष्मान् एधि भोः इति मूले उदाहृतं, परन्तु भाष्ये उदाहरणम् एवं दृश्यते। कथं दृश्यते? आयुष्मान् एधि देवदत्त भोः। तत्र भोस् इति शब्दः यः, सः शब्दः वस्तुतः अव्ययरूपः भवति। अव्ययत्वं अस्य शब्दस्य भवति। समीचीनम्। एवं तर्हि भोस् इत्यत्र इति शब्दे एतस्य शब्दस्य वार्तिकेन विकल्पेन प्लुतः खलु उच्यमानः वर्तते। स च आयुष्मान् एधि भोस् इत्यत्र इति वाक्यस्य अन्ते भोस् इति यत् पदं वर्तते, तस्य पदस्य यः टी भागः वर्तते, कः वर्तते? ओस् इति। ओसि अपि ओ इत्यस्य प्लुतः भवति। कुतः? अचश्च इति परिभाषायाः उपस्थित्या। तस्य सूत्रस्य अस्माभिः विस्तरेण व्याख्यानं परिभाषाप्रकरणे आरम्भे एव कृतं। ह्रस्वदीर्घप्लुतशब्दैः यत्र ह्रस्वदीर्घप्लुतकार्याणि विधीयन्ते तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते इति तस्य सूत्रस्य अर्थः तत्र अस्माभिः दृष्टः। समीचीनम्। एवं तर्हि मूले पश्यन्तु, तत्र ओ इत्यस्य एव प्लुतः कृतः वर्तते। आयुष्मान् एधि भोः, तदनन्तरं विसर्गः अस्ति। विसर्गः नाम सः स अस्ति। भोस् इत्यस्य स इति अस्ति। भोस् इति शब्दात् सुप्रत्ययः भवति। सुप्रत्ययस्य हल्याभ्यो दीर्घात् स्युतिस्पृक्तं हलित्यनेन सूत्रेण लोपः भवति। यः शब्दस्य नाम भोस् इत्यस्य यः सकारः तत्र अवशिष्टः भवति, तस्य स्थाने ससजुषोरुः इत्यनेन सूत्रेण पठिष्यमाणेन ऋत्वं भवति। तस्य र अवशिष्यते। तस्य च खरवसानयोर्विसर्जनीयः इत्यनेन सूत्रेण विसर्गत्वं भवति।
अतः भोः इति प्रयोगः भवति। विकल्पेन एषा व्यवस्था। वेति वाच्यम् इत्युक्तम्। विकल्पेन उक्तम् इत्यतः तत्र पक्षे न भवति इत्यपि स्मर्तव्यम्। अपरस्मिन् पक्षे एषा व्यवस्था न भवति। उत्तमं कथयति। व्याख्यातारं पश्यन्तु। अत एव प्रत्यभिवादवाक्यान्ते, नाम अतः एव प्रत्यभिवादस्य वाक्यं यद् वर्तते तस्य अन्ते नाम्नः अनन्तरं भोशब्दस्य भवशब्देन नाम्नः अनन्तरं भोशब्दस्य कोमा एतावत्पर्यन्तम् अर्धं वाक्यं, नाम एकं वाक्यम्। अवगतं खलु? नाम प्रत्यभिवादवाक्यं यदस्ति तस्य अन्ते नाम्नः अनन्तरं भोः इति शब्दस्य, अग्रे कथयति, भवशब्देन एधिशब्दस्य च प्रयोगविकल्पः गम्यते इति। एवं खलु? आयुष्मान् एधि भोः इति। नाम प्रत्यभिवादवाक्यस्य अन्ते नाम्नः अनन्तरं भोशब्दः प्रयुज्यते अपि नापि प्रयुज्यते, तस्य विकल्पः अस्ति। प्रयोग भो इति शब्दस्य एव विकल्पः वर्तते। अपि च कः विकल्पः? भवशब्देन एधिशब्दस्य च प्रयोगविकल्पः गम्यते। नाम भवशब्देन सह एधि, नाम आयुष्मान् भव इत्यपि वक्तुं शक्नुमः। पक्षे आयुष्मान् एधि इत्यपि वक्तुं शक्नुमः। केन गम्यते? तदेव भाष्यस्थं प्रयोगं दृष्ट्वा वयम् एवं वक्तुं शक्नुमः। कथयति खलु? आयुष्मान् एधि भोः, आयुष्मान् एधि देवदत्तभोः इति भाष्यं। नाम भाष्ये एवं रीत्यापि उदाहरणानि लभ्यन्ते इति। समीचीनं। तर्हि एतावता अस्माभिः वार्तिकस्य तु एतावदेव कार्यम् अस्मिन् उदाहरणे, यद् भोस् इति शब्दस्य तत्र प्लुतः विधीयते इति। एवं खलु? तत्र भोस् इति शब्दः अस्ति वा, भू इति शब्दः अस्ति वा इत्यपि कदाचित् भवतां जिज्ञासा स्यात्। यतः वार्तिकस्य मूलं यदि पश्यामः तत्र भोराजन्य इति श्रूयते, न तु भोस् राजन्य इति श्रूयते। इति चेत् तत्र भोस् इत्येव अव्ययं भवति, परन्तु तत्र सन्धिवशात्, नाम वार्तिके सन्धिवशात् सः स न श्रूयते। कथं प्रक्रिया भवति? भोस् राजन्य, सस्थाने रु, भोरु राजन्य, रु इत्यस्य र अवशिष्यते, भोरु राजन्य। ततः र इति यः वर्तते तस्य रोरि इत्यनेन लोपः भवति, भोराजन्य। अतः एवं सन्धिकार्यम् अत्र वर्तते। वयम् अग्रे पठिष्यामः, एतत् सन्धिकार्यविषये अपि विस्तरेण सन्धिप्रकरणे पठिष्यामः। समीचीनम्। एवञ्च एवं रीत्या अत्र अस्माभिः भवति अवगन्तव्यम्। इदानीम् अपरः विषयः उक्तः तत्र राजन्य इति। तद्विषये कथयति व्याख्याता, राजन्ये यथा इति। नाम राजन्यः कस्य कृते उच्यते? क्षत्रियस्य कृते उच्यते। तस्य उदाहरणानि यच्छति। मूले पश्यन्तु, आयुष्मान् एधि इन्द्रवर्मान् इति एकं प्लुतपक्षे उदाहरणम्। आयुष्मानेधि इन्द्रवर्मन् इति प्लुतरहितम् उदाहरणम् अन्यत् वर्तते। एवं खलु? इन्द्रवर्मन् कस्यचित् क्षत्रियस्य नाम। तत्र वस्तुतः नाम इन्द्र, परन्तु
बोधकः शब्दः अपि अत्र वर्मन् इति योजितः वर्तते. इन्द्र इति वर्मा, इन्द्रवर्मा, इन्द्रवर्मन् इति तत्र प्रयोगः कृतः वर्तते समस्तपदस्य अन्ते. समस्तपदं किम्? इन्द्रवर्मन् इति. तर्हि तत्रापि होराजन्य इति वार्तिकेन इत्यादिवार्तिकेन क्षत्रियवाचकस्य, राजन्यः अर्थात् क्षत्रियः, क्षत्रियवाचकस्य शब्दस्यास्य टेः प्लुतः कृतः वाक्यस्य अन्ते. वाक्यस्य टेः प्लुतः क्रियते विकल्पेन. इन्द्रवर्मन् इति तत्र सम्बोधने भवति. प्रथमाविभक्तौ तु कानि रूपाणि भवन्ति? वर्मा, वर्माणो, वर्माणः, एवं रीत्या रूपाणि. इन्द्रवर्मा, इन्द्रवर्माणो, इन्द्रवर्माणः, एवं रीत्या रूपाणि भवन्ति. सम्बोधने इन्द्रवर्मन् इति एवं रूपं भवति. तर्हि तत्र सम्बोधनं कर्तव्यं. तर्हि तस्य टेः प्लुतः भवति, स च उदात्तः. अतः वर्मन् इत्यत्र अन् इति यः टिभागः तत्र नकारात् पूर्वं यः अकारः तस्य प्लुतः भवति इन्द्रवर्मान् इति. समीचीनम्. पक्षे न भवति यदि, तर्हि इन्द्रवर्मन् इति प्लुतरहितं रूपमपि वयं प्राप्नुमः. इति राजन्यवाचकानाम् अर्थात् क्षत्रियवाचकानाम् एषा व्यवस्था. एवमेव अन्येपि ये शब्दाः भवन्ति क्षत्रियवाचकाः अथवा क्षत्रियनामानि, तेषामपि एवं विकल्पेन अस्माभिः प्लुतः टेः वक्तव्यः इति. ततः अग्रे वैश्ये यथा तत्र कथयति. विषः अपि ग्रहणं कृतं खलु. भोराजन्यविषां, विट् अर्थात् वैश्यः, वर्णविशेषः तत्र उच्यते, उदाह्रियते. आयुष्मान् एधि, नैव आयुष्मान् एधि इन्द्रपालिता इति इत्यपि तत्र इति उदाहरणं वैश्यस्य सम्बोधने प्लुतविकल्पस्य वर्तते. कथयति व्याख्याता. आयुष्मान् एधि इन्द्रपालिता इति प्लुतपक्षे रूपम्, इन्द्रपालिता इति प्लुताभावपक्षे रूपम् इति भाष्यं. नाम भाष्ये एवम् उदाहृतं वर्तते. एवं खलु. कस्यचिद् वैश्यस्य नाम इदम्. अतः तत्र तस्य कृते एवं रीत्या प्लुतविधानस्य व्यवस्था एषा काचित् विशिष्टा वार्तिकेन उच्यते. कथयति अग्रे कथयति. अत एव भाष्यात् प्रत्यभिवादवाक्ये शर्मान्तं ब्राह्मणस्य, वर्मान्तं क्षत्रियस्य, पालितान्तं वैश्यस्य इति विधयोऽपि प्रवर्तन्ते इति गम्यते इति. पूर्वं कश्चन पक्षः उपस्थापितः खलु व्याख्यायामेव गतपाठे. एवं खलु. भवन्तः पश्यन्तु, यदि पङ्क्तिम् अन्विष्य पठितुं शक्नुवन्ति तर्हि पश्यन्तु. अहं पठन्नस्मि. किं प्रतिपादितमासीत्? अत्र प्रत्यभिवादवाक्ये शर्मान्तं ब्राह्मणस्य इत्यादि न भवति. एचोपरिगृह्यस्य इति सूत्रे शर्मादिशब्दं विना केवलस्य नाम्नः भाष्ये उदाहरणात् उक्तमन्वादिस्मृतिविरोधाच्च इति. नाम भाष्ये क्वचित् एकत्र कस्मिंश्चित् अन्यस्मिन् स्थले क्व एचोपरिगृह्यस्य इत्यादि सूत्रस्य पठनसमये तत्र शर्मान्तम् उदाहरणं न दत्तम्. अतः शर्मान्तम् अत्र शर्मन् शब्दस्य तत्र प्लुतः न भवति, नाम्नः एव प्लुतः भवति, गोत्रस्य वा भवति इति तदा एवं पठितम्. अधुना किं वदन् अस्ति पश्यन्तु. नाम भाष्ये एतादृशानि उदाहरणानि उक्तानि सन्ति. कानि? इन्द्रवर्मन्, इन्द्रवर्मन्, इन्द्रपालित, आयुष्मान् भोः इत्यादीनि उदाहरणानि, इमानि सर्वाणि अपि भाष्ये उक्तानि सन्ति.
तेन किं ज्ञायते यत् प्रत्यभिवादवाक्ये शर्मान्तं ब्राह्मणस्य नाम ब्राह्मणस्य शर्मणे इति शब्दस्य प्रयोगं कृत्वा वर्मान्तं क्षत्रियस्य वर्मन् इति शब्दस्य क्षत्रियस्य कृते वर्मन् इति शब्दस्य प्रयोगं क्षत्रियस्य कृते कृत्वा पालितान्तं वैश्यस्य तत्र पालित् इति शब्दस्य प्रयोगः वैश्यस्य कृते कृत्वा एते वैश्यस्य इति विधयः नाम एवं रीत्या एतेषां शब्दानां प्रयोगे अपि तत्र प्लुतविधानं प्रवर्तते नाम प्लुतविधयः अत्र प्रवर्तन्ते इति अत्र अवगन्तव्यं। कुतः अग्रे कथयति उक्तभाष्यमन्वादिस्मृतिविरोधाद् विकल्पः भाष्यस्मृत्योः मध्ये विरोधः आयाति तर्हि गतपाठे अस्माभिः यः सिद्धान्तः प्रतिपादितः नाम तत्र उक्तं खलु मनोः श्लोके किम् अकारश्चास्य नाम्नः अन्ते वाच्यः पूर्वाक्षरः प्लुतः इत्युक्तं खलु। तर्हि एतावदुक्तं चेत् तर्हि नाम्नः इति स्पष्टं भवति खलु। शर्मन् वर्मन् इन्द्र पालित इत्यादीनि तु नामानि न खलु भवन्ति कस्यापि। आम् तत्तद् वर्णस्य कृते विशेषणपदविशेषाः इमे भवन्ति। तर्हि एतेषां तत्र स्मृतिवाक्यानुसारं तु प्लुतत्वं न स्यात् वा न वा। परन्तु प्लुतत्वं भवति एतेषामपि। कुतः भाष्ये तथा उदाहरणानि प्रदत्तानि अतः। तथा चेत् स्मृतौ भाष्ये च विरोधः खलु जायते। विरोधः यदि जायते तर्हि अस्माभिः न तु मनुः त्यक्तुं शक्यः न च भाष्यं त्यक्तुं शक्यते न च पतञ्जलिः त्यक्तुं शक्यः। कुतः द्वौ अपि ऋषीस्तः। महर्षिणा मनुना यदुक्तं तदपि अस्माकं प्रमाणं भवति। आं तादृशाः प्रयोगाः लोके व्यवहृताः दृष्टाः इति कृत्वा ऋषिणा पतञ्जलिना अपि महाभाष्ये तादृशाः प्रयोगाः आनीय प्रदत्ताः। यथा व्याकरणं प्रयोगो वा लोकानुसारं भवति। अतः अस्माभिः पतञ्जलेः मतमपि तत्र अङ्गीक्रियते। अतः अस्माकं कृते तु सः विकल्पः सिद्धः। एषा च परिपाटी तत्र पाणिनिना एव अस्माकं कृते पाठिता वर्तते। लोपः शाकल्यस्य इति कथयति। शाकल्यस्य लोपः भवति अन्येषां मते तु न भवति इति तत्र शाकल्यस्य अन्येषाञ्च मते विरोधत्वात् अस्माभिः किं ग्राह्यम् इति चेत् उभयोः मतं ग्राह्यम्। परन्तु एतादृशं मतग्रहणम् अपि व्याख्यानाधीनं वस्तुतः। तादृशः प्रयोगः अस्ति वा न वा इति सर्वम् आलोड्य एव वयं ऋषीणां वचनेषु असन्देहं कुर्वन्तः अस्तु। तैः तत्र परिश्रमेण इदं सर्वम् अन्विष्य अत्र लिखितम् अस्ति। अतः निश्चयेन इदं प्रमाणभूतम् एव वर्तते। अस्य अनुकरणम् अस्माभिः कर्तव्यमेव इति कृत्वा वयं तत्र सङ्गतिं कुर्मः। एवं खलु अस्माकं कृते सः विकल्पः एव भवति। परन्तु सर्वेषु विषयेषु तथा न भवति। मया कुतः उक्तः इति चेत् कस्मिंश्च सन्दर्भे ततो अहं वदन्नस्मि इति चेत् अस्माकं ग्रन्थेषु तत्रापि विशिष्य महाभारतकालात् परं यदा यदा विभिन्नाः संस्कृतयः पाश्चात्यजनाः विभिन्नमतानुयायिनः वैदिकधर्मस्य आत्मानं शत्रवः मन्यमानाः आत्मानं शत्रुं मन्यमानाः भारतदेशं प्रति आगताः तर्हि तैः बलेन छलेन कपटेन धौर्तेन मिथ्याचारेण अस्मद्ग्रन्थेषु मिश्रणाय पर्याप्ततया यत्तं मिश्रणं कृतञ्च। अतः
केचन अंशाः तादृशाः अपि सन्ति येषु कथञ्चिदपि समन्वयनम् एव न भवितुमर्हति। यथा गोमांसभक्षणं, मांसभक्षणम्, अस्पृश्यतायाः तत्र प्रबलतया समर्थनं, पशुबलिः भवति, परन्तु तत्र पशुशब्दस्य कः अर्थः? पशुबलेः विधानं किं, कीदृशं, का परिभाषा तत्र विभिन्नम् एव मतं स्वीकृत्य पृथगेव अनाचारः। अतः एतादृशाः अंशाः अपि अस्माभिः जागरूकतया तत्र शास्त्रे द्रष्टव्याः, यत् किम् अत्र सत्यं किम् असत्यं, क्व ग्रन्थस्थः एव अन्तः विरोधः, सः विरोधः अस्त्यपि वा न वा, का तत्र विवक्षा, कः अन्तिमः सिद्धान्तः इति सर्वं पर्यालोडनीयं भवति। यत्र तु एतादृशाः विषयाः वर्तन्ते, शब्दविवेचनपरकाः विषयाः, शब्दस्तु लोकात् स्वीक्रियते अन्वाख्यानाय अथवा वेदात् स्वीक्रियते। वेदे प्रक्षेपः न जातः, न चास्ति, न च अग्रेपि भविष्यति। कुतः इति चेत् तस्य रक्षणपरिपाटी तथा सुदृढा आसीत्, अस्ति च। जटामाला इत्यादि पाठैः अतीव श्रमेण तपसा च अस्मात् पूर्वजैः वेदः रक्षितः वर्तते। अतः तत्र प्रक्षेपः न भवितुमर्हति। न अयं विषयः अपि प्रक्षेपस्य न, परन्तु ग्रन्थद्वये विरोधः उत्पन्नः तर्हि अस्माकं तु ऋषिद्वये अपि सम्मानदृष्टिः भवति। वयं द्वयोः अपि मतं स्वीकृत्य कथयामः, विकल्पेन भवति। नाम नाम्नः अन्ते वर्मन् शर्मन् इत्यादीनां शब्दानां प्रयोगो भवति, तेषां प्लुतोऽपि भवति इति भाष्यप्रामाण्यात्। नाम्न एव तत्र प्लुतः भवति इति स्मृत्यादिप्रामाण्येन अस्माभिः तादृशः अर्थः तत्र स्वीक्रियते। समीचीनं। क्वचित् असङ्गतः विरोधः त्यज्यते अपि इत्यपि अस्ति अस्माकं परिपाटी, परन्तु तदर्थं विशिष्टानि कानिचन भिन्नानि स्थलानि भवन्ति, यत्र महाविरोधः असङ्गतः च विरोधः भाति, क्वचित् विपरीतमेव वचनं दृश्यते। अतः एव वदामः वयं, यथा श्रुतिस्मृत्योः श्रुतिरेव बलीयसी, नाम श्रुतिप्रामाण्यं स्वीकर्तव्यं वा स्मृतिप्रामाण्यं स्वीकर्तव्यं वा, उभयोः किं प्रामाण्यं स्वीकर्तव्यं वा, तत्र वयं कथयामः श्रुतेरेव प्रामाण्यं स्वीकर्तव्यं। यदि स्मृतौ श्रुतिविरोधः दृश्यते तर्हि स्मृतिस्त्याज्या इत्यपि वदामः। परन्तु प्रकृतप्रसङ्गे यद्यपि श्रुतिस्मृतिविरोधो नास्ति, अत्र तु एकत्र महाभाष्यं वर्तते, अपरत्र च तत्र अस्माकं स्मृतिग्रन्थः वर्तते। अत एव अत्र उभयोः ऋष्योः मतं पुरस्कृत्य अस्माभिः प्रवर्त्यते। समीचीनम्। अग्रे कथयति व्याख्याता, अत्र भाष्ये अपर आह इत्युक्त्वा, नाम कश्चन अन्यः कथयति, किं कथयति इत्युक्त्वा अग्रे कथयति, प्रत्यभिवादे सर्वस्य नाम्नः भो शब्दः आदेशः वक्तव्यः इति। नाम प्रत्यभिवादविषये इदं मतम् अन्यस्य कस्यचित् आचार्यस्य अत्र उच्यमानं वर्तते भाष्यकारेण। नाम अपर आह, नाम अपरः आह, अपरः कश्चन नाम अन्यः कथयति। किं कथयति? प्रत्यभिवादे सर्वस्य एव नाम्नः, नाम यः कोऽपि वा भवतु, तस्य सर्वस्यापि नाम्नः भो शब्द आदेशः वक्तव्यः। नाम भो शब्दः भोः इति आदेशः वक्तव्यः इति पठित्वा आयुष्मान् एधि भोः इत्येतावदेव सर्वत्र प्रत्यभिवादम् इत्युक्तम् इति। कश्चन एवं कथयति, यद्यपि भाष्यकारस्य स्वकीयं मतं नेदं, स्वकीयं व्याख्यानम् इति नास्ति, सः तु अन्यस्य कस्यचित् आचार्यस्य विषये तत्र प्रतिपादयन् कथितवान्। किं नाम कश्चन आचार्यः एवं कथयति यत् प्रत्यभिवादस्य अन्ते सर्वस्यापि नाम्नः स्थाने भो इति आदेशः एव भवतु। अतः आयुष्मान् एधि भोः
इत्यतावता एव सर्वत्रापि प्रत्यभिवादवाक्यं व्यवहर्तव्यम् इत्यर्थः इत्युक्तं क्व भाष्ये उक्तम् इत्यर्थः। एवं रीत्या तत्र व्यवहर्तव्यम् इति अर्थः। एवं रीत्या अत्र विशेषः कश्चन उक्तः अभूत्। एतावान् एव च विशेषः एतत् सूत्रगतः भवति। किं सूत्रम्? तत्र प्रत्यभिवादे शूद्रे यतः एतत् सर्वमपि किं स्त्रियान् भोजराजन्यविषां वेति वक्तव्यम् अथवा एतदेव भोजराजन्यविषां वेति वक्तव्यम् एतत् सर्वमपि अथवा मध्ये एकं वार्तिकं पठितमासीत् यस्मात् स्त्रियान् इति स्वीकृतं दीक्षितेन अशूद्रस्त्यसूयकेषु इति वक्तव्यम् इति व्याख्यायां यद् पठितं इदं सर्वमपि प्रत्यभिवादे शूद्रे इत्यस्य सूत्रस्य प्रपञ्चनं भवति। समीचीनं। तर्हि अयम् एकः प्लुतस्य कश्चन प्रकारः वर्तते। किमर्थम् अयं प्लुतः आरब्धः अस्ति जानन्ति खलु? वयं कस्मिन् प्रकरणे स्मः? प्रकृतिभावप्रकरणे स्मः। तर्हि किमर्थम् अयं प्लुतः अपेक्षितः इति चेत् अचिपरतः अस्य नित्यतया प्रकृतिभावः भवतु इति एतदर्थम्। अतः भवन्तः आयुष्मान् एधीन्द्रपालिता इति एतदनन्तरं वाक्यान्तरस्य तादृशस्य आरम्भं कुर्वन्ति यस्य आरम्भे अच् अस्ति। तर्हि आयुष्मान् एधीन्द्रपालिता इत्यस्य वाक्यस्य अन्ते विद्यमानस्य पदस्य टेः प्लुतः दीर्घसन्धिं न प्राप्नोति। अग्रिमवाक्यस्य अचासः अथवा यत्किमपि सन्धिकार्यं न प्राप्नोति अपि तु प्रकृत्या तिष्ठति, प्रकृतिभावेन तिष्ठति। तादृशम् उदाहरणं नाम प्रकृतिभावयुक्तम् उदाहरणम् अग्रिमे सूत्रे स्फुटं भविष्यति। यद्यपि इमानि अपि भवितुम् अर्हन्ति, क्लेशो नास्ति, परन्तु इतोपि स्फुटम् अग्रिमे सूत्रे अग्रिमस्य सूत्रस्य अथवा ततोपि अग्रिमस्य सूत्रस्य पठनसमये भविष्यति। समीचीनम्। अस्तु, अधुना तर्हि वयम् इदानीम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं किं कथयति इति द्रक्ष्यामः। समीचीनं भवतु। अग्रिमं सूत्रं भवति दूराद्धूते च इति। तत्र दूरात् इति एकं पदं वर्तते। तच्च सप्तमी विभक्ते पञ्चमी विभक्तेः एकवचनान्तं पदं भवति। किं? दूरात्। हूते द्वितीयं पदं किमस्ति? हूते। धूते इति नास्ति, हूते इति अस्ति। अस्माभिः स्थानेन्तरतमः इति परिभाषा पठनवेलायां तत्र गुणकृत आन्तर्यस्य व्याख्यावेलायां वाग्घरिः इति सूत्रं वाग्घरिः इति रूपं साधितम् आसीत्। तस्य साधनायै झयोः इति सूत्रं तत्र स्मृतं, न तु एतावता तत् सूत्रं पठितं वर्तते, परन्तु स्मृतं। तेन सूत्रेण तत्र पूर्वसवर्णकार्यं क्रियते, नाम पूर्वसवर्णत्वं तत्र विधीयते। समीचीनं। तर्हि तादृशं पूर्वसवर्णत्वमेव अत्रापि वर्तते। क्व? दूरात् धूते, अर्थात् अस्य सन्धिविच्छेदः कथं? दूरात् हूते इति। तर्हि अत्र स्थानेन्तरतमः इत्यस्याः परिभाषायाः किं प्रयोजनम् इति चेत् भवन्तः सामान्येन झयोः अन्यतरस्याम् इति सूत्रस्य अर्थं जानन्तः अत्र पूर्णतया स्थानेन्तरतमः इत्यत्र यथा विचारः कृतः तादृशं विचारम् अत्रापि भवन्तः कर्तुं शक्नुवन्ति।
दूरात् हूते इत्यत्र सन्धिकार्यार्थम् इति। तत्र दूराद् हूते इति वस्तुतः विग्रहः भवति, एवं खलु। अतः पूर्वसवर्णत्वेन तत्र हकारस्य स्थाने धकारः लब्धः भवति। अतः दूराद् हूते एवं रीत्या सूत्रे लभ्यते, श्रूयते। वस्तुतः तत्र हूते इति भवति। च इति तृतीयं पदं भवति। समीचीनम्। तत्र किं कथयति व्याख्याता तत् द्रष्टव्यम्। यत्र प्रदेशे स्थितस्य प्रयत्नोच्चारितं शब्दं बोध्यमानः न शृणोति, बोध्यमानो न शृणोति, किन्तु अधिकं प्रयत्नम् अपेक्षते, तद्दूरम् इत्युच्यते। सूत्रे मुख्यतया पदद्वयमागतं खलु, दूरात् हूते। इदानीं तत् पदद्वयस्यापि अर्थं कृत्वा दर्शयन् अस्ति अस्माकं कृते व्याख्याता। नाम आदौ दर्शयति दूरं नाम किं, सम्यक्तया शृण्वन्तु। अग्रे बहुत्र अष्टाध्याय्यां दूरशब्देन व्यवहारः भविष्यति। समीचीनम्। अथ दूरं नाम किं तदत्र उच्यमानं वर्तते। किं पुनः पश्यन्तु, तस्य अर्थमपि जानन्तु। यत्र देशे स्थितस्य, नाम यस्मिन् देशे यः कश्चन स्थितः भवति तस्य प्रयत्नोच्चारितं शब्दं, नाम प्रयत्नेन उच्चारितः यः शब्दः, तं शब्दं बोधयमानः न शृणोति। नाम यस्य बोध्यमानः न बोध्यमानः न शृणोति। नाम वयं यस्य बोधनं कुर्वन्तः भवामः अथवा आह्वानं कुर्वन्तः भवामः अथवा सम्बोधनं कुर्वन्तः भवामः, सः श्रोतुं न शक्नोति अस्माकं वाचं। किन्तु अधिकं प्रयत्नम् अपेक्षते। नाम अस्माकं बोधनम् अथवा सम्बोधनं श्रोतुं सः यस्मिन् देशे स्थितः वर्तते, सः स्थितः जनः अस्माकं मुखात् किञ्चित् अधिकं प्रयत्नम् अपेक्षते अस्माभिः कृतस्य बोधनस्य श्रवणं कर्तुम् अथवा सम्बोधनस्य श्रवणं कर्तुम्। अभिप्रायः एषः। अस्माभिः तत्र इतोपि उच्चैः वक्तव्यं भवति, एवं खलु। तत्र अधिकः प्रयत्नः अपेक्षितः भवति, एवं खलु। एवं रीत्या अधिकेन प्रयत्नेन यस्मिन् देशे कश्चन अस्माकं शब्दं श्रोतुम् अथवा आह्वानं श्रोतुं पारयति, सः देशविशेषः दूरशब्दवाच्यः भवति। नाम दूरशब्देन उच्यते इत्यर्थः। एवं खलु। इति तु दूरशब्दस्य विषये निर्वचनं कृतवान्, तस्य व्याख्यानं कृतवान्। अग्रे इदानीं हूतशब्दस्य विषये कथयति। नाम हूतशब्दस्य कोऽर्थः इति कथयति हूतम् आह्वानम् इति। हूतम् अर्थात् आह्वानम् इति। ह्वे इति धातुः भवति, तस्य ह्वे इति अवशिष्यते, तस्य क्तप्रत्ययान्तम् इदं रूपं भवति। अतः एव अग्रे कथयति भावे क्तः। नाम अत्र भावे क्तप्रत्ययः वर्तते इत्यर्थः। सम्यक्। क्व हूतम् इत्यत्र आहूतम् इति वदामः खलु, तत्र आङ् उपसर्गः अवसार्यते यदि किम् अवशिष्यते, हूतम् इत्येव अवशिष्यते इति। ह्वे इति धातुः भवति, ह व ए ह्वे, ह्वे इति। ञतः अपि इति संज्ञात्वात् ह्वे इत्येव अवशिष्यते। सम्यक्। भावे क्तप्रत्ययः अत्र ह्वे धातोः यदा भवति तदा हूत् इति शब्दः सिद्धः भवति इति अभिप्रायः वक्तव्यस्य। अग्रे कथयति सम्बोधनमिह विवक्षितम् इत्युच्यते।
नाम दूरात् सम्बोधनं कस्यचित् कर्तव्यं यदि तादृशी अत्र विवक्षा वर्तते इत्यर्थः। अग्रे कथयति वाक्यस्य टेः प्लुत उदात्तः इत्यधिः कृतं। नाम तस्य तद् अधिकारसूत्रं तु अस्ति एव, तस्य अधिकारसूत्रस्य अत्र अनुवर्तनं भवति। कस्य? वाक्यस्य टेः प्लुत उदात्तः। अग्रे कथयति तदाह दूरात् सम्बोधन इत्यादिना। अधुना सूत्रार्थं पश्यन्तु उपरि किम् उक्तवान्। दूरात् सम्बोधने यद्वाक्यं तस्य टेः प्लुतः स्यात् इति। सम्यक्। अतः अस्मिन् सूत्रे वयं तादृशम् उदाहरणं द्रक्ष्यामः यस्मिन् सूत्रे दूरात् एव कस्यचित् आह्वानं भवति, एवं खलु। दूरात् कस्यचित् सम्बोधनं वा क्रियते तर्हि तस्मिन् सम्बोधनवाक्ये यः टिभागः वर्तते तस्य टिभागस्य तत्र प्लुतः भवति। एवमेव खलु उक्तं सम्बोधनवाक्ये सम्बोधने यद्वाक्यं तस्य टेः प्लुतः भवति इति। अग्रे पुनः कथयति। किं कथयति तत् पश्यन्तु। यदि तु आह्वानमेव अत्र विवक्षितं स्यात्, एवं खलु। नाम सामान्यमेव आह्वानम् अत्र न विवक्षितं वर्तते, परन्तु कश्चन यः दूरे स्थितः वर्तते सामान्यतया आह्वानस्य शब्दं श्रोतुं यः न शक्नोति, तादृश अवस्थायां यत् सम्बोधनं यद् आह्वानं क्रियमाणम् अस्ति तदत्र विवक्षितं वर्तते इति कथयति एतेन वाक्येन व्याख्याता। किं यदि तु आह्वानमेव अत्र विवक्षितं स्यात् तर्हि एहि देवदत्ता इत्यादौ आह्वानवाचकपदे सत्येव स्यात्। नाम सामान्यम् आह्वानवाचकपदं यद् वर्तते तत्पदे सत्येव अत्र तत्र प्लुतविधानं स्यात्, एवं खलु। कथयति सम्बोधनपरत्वे तु, नाम विशिष्टम् अत्र सम्बोधनम् इदं वर्तते। सम्बोधनपरत्वे तु तत् तदन्यत्रापि भवति इति अभिप्रेत्य उदाहरति। नाम सम्बोधनपरत्वे सति, नाम सम्बोधनं यदा कर्तव्यं वर्तते अस्माभिः तर्हि सामान्यं सम्बोधनम् एकं भिन्नं, दूरे स्थितस्य आह्वानरूपं सम्बोधनं किञ्चित् भिन्नम्। अतः दूरात् यस्य आह्वानं क्रियमाणं वर्तते स आह्वानपूर्वकं यः दूरे स्थितः सम्बोध्यमानः वर्तते तत्र प्लुतः अपेक्षितः। वाक्यस्य टेः स्थाने वाक्यस्य टेः प्लुतविधानं तत्र अपेक्षितम् इति अभिप्रेत्य उदाहरति। नाम एतादृशम् अभिप्रायं मनसि कृत्य तत्र उदाहरणं प्रस्तौति। किम् उदाहरणं पश्यन्तु। सक्तून् पिब देवदत्ता इति इत्यस्ति। समीचीनं। तत्र देवदत्तः दूरे स्थितः वर्तते, एवं खलु उक्तं खलु। सूत्रार्थस्य सङ्गतिः इदानीम् उदाहरणे कर्तव्या वर्तते। दूरात् सम्बोधने यद्वाक्यं तस्य टेः प्लुतः स्यात् इति। तर्हि तत्र दूरे स्थितः कश्चन अत्र आहूयमानः वर्तते, हूयमानः वा वर्तते इति, सम्बोध्यमानः वा वर्तते। सः कः वर्तते? सः देवदत्तः वर्तते। तस्य कृते किम् उच्यमानं वर्तते? सक्तून् पिब इति। नाम भोः आगच्छ, अत्र सक्तवः सन्ति,
तान् पिब। सक्तुः भवद्भिः ज्ञायेत कश्चन वस्तुतः खाद्यपदार्थः भवति, चूर्णपदार्थः भवति। सः जले मिश्रीक्रियते अथवा तक्रे मिश्रीक्रियते। जले अथवा तक्रे वा तस्य मिश्रणं विधाय तत्र किञ्चित् लवणं वा मधुरं वा संयोज्य पानं क्रियते तस्य चूर्णविशेषस्य। स च चूर्णविशेषः चणकान् भर्जयित्वा अथवा गोधूमं भर्जयित्वापि भवति, अथवा धान्येषु तत्र चणकसदृशं नाम बीजाकारः चणकवत् भवति, आकृतिः तद्वत् न, किञ्चित् भिन्ना भवति आकृतिः। तस्य आङ्ग्ले कॉर्न् इति वदामः, हिन्दीभाषायां मक्की इति वदामः। संस्कृतेन सद्यः तदर्थं पद्यं न स्मरामि, कोशः द्रष्टव्यः। तस्य अपि भर्जनं कृत्वा सक्तवः निर्मीयन्ते। नाम चूर्णविशेषः तेषां बीजानां निर्मीयते। स च तत्र घर्मकालस्य ग्रीष्मऋतौ भुज्यमानः कश्चन पदार्थविशेषः भवति, तक्रेण मिश्रीकृत्य सेव्यते। अतः तस्य कृते उच्यते, स च शब्दः पुल्लिङ्गे भवति, सक्तुः इति उकारान्तः सक्तु इति शब्दः तत्र भवति। अतः सक्तून् पिब देवदत्ता इति तत्र प्लुतप्रगृह्य अचिनित्यम् इत्यत्रापि एतादृशम् उदाहरणम् अस्माभिः दृष्टं। तत्र पश्यन्तु किम्, आगच्छ कृष्ण अत्र गौश्चरति। नाम स दूरे विद्यमानः, तत्र व्याख्यायामपि उक्तमासीत् तत्रैव किं दूरात् धूते च इति णकारात् अकारः प्लुतः इति। नाम कृष्णः दूरे वर्तते, अत्र गोपाः वर्तन्ते, कृष्णस्तु तत्रैव तिष्ठति यत्र गावः भवन्ति। अतः ते तस्य आह्वानस्य व्याजम् अन्विष्य झटिति आगमिष्यति कृष्णः अस्माकं सविधे, यदि एवं वदामः यद् गावः अत्रैव सन्ति। यतः गोप्रियः कृष्णः, अतः तस्य कृते गोपाः दूरात् आह्वानं कुर्वन्ति, आगच्छ कृष्ण इति। अतः तत्र दूरात् धूते च इत्यनेन प्लुतविधानं भवति इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। एवमेव अन्यानि तानि सर्वाणि अपि उदाहरणानि अत्र भवितुम् अर्हन्ति, यत्र वयं दूरात् सम्बोधने कस्यचित् वाक्यस्य प्रयोगं कुर्वन्तः स्मः। तद्वाक्यस्य अन्ते नामवाचकं पदं, गोत्रवाचकं वा पदम् अथवा उपरि ये परिगणिताः वर्मन्, शर्मन्, भोः इत्यादि अथवा पालित् इत्यादयः ये परिगणिताः ते वा भवन्ति, तर्हि तेषां प्लुतः भवति इति दूरात् सम्बोधने क्रियमाणे। समीचीनम्। अयं कश्चन विशेषः अस्मिन् सूत्रे वर्तते। समीचीनम्। इदानीम् अस्माभिः अग्रिमं सूत्रम् अत्र पठनीयम् अस्ति। प्लुतविधानमेव करोति अग्रिममपि सूत्रं। तच्च सूत्रम् एवं वर्तते, हैहे प्रयोगे हैहयोः इति। तत्र सूत्रे द्वे पदे स्तः। हैहे प्रयोगे इति एकं पदं, हैहयोः इति च पदान्तरम्। तत्र उच्यते हैहे इति अव्यये सम्बोधनद्योतके इति। नाम शब्दद्वयं वर्तते, एकं है अपरञ्च हे।
अनयोः अव्ययत्वेन व्यवहारः वर्तते। किं नाम अव्ययं? यद्यपि विस्तरेण अग्रे पठिष्यते, परन्तु भवद्भिः श्रुतमपि स्यात्, नापि श्रुतं यदि तर्हि तत्र उच्यते, प्रसिद्धः कश्चन महाभाष्यस्य श्लोकः, सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्न व्येति तदव्ययम्। सर्वासु विभक्तिषु, सर्वेषु वचनेषु, सर्वेषु अपि लिङ्गेषु समानम् एव भवति यस्य रूपं, यन्न व्येति, नाम यस्य रूपं विभक्तं न भवति, पृथक्तया यस्य रूपश्रवणं रूपदर्शनं वा न भवति, तदव्ययं भवति इति। तत्र अव्ययानि बहुप्रकारकाणि भवन्ति, तानि अस्माभिः उत्तरोत्तरं ज्ञास्यन्ते। विशेष्य अव्ययप्रकरणमेव तत्र वर्तते, षड्लिङ्गप्रकरणान्ते तत्र ज्ञास्यते। समीचीनं। कथयति अग्रे, तयोः प्रयोगे, कयोः प्रयोगे? है हे इति एतद् यद् अव्ययद्वयं, तयोः द्वयोः अव्यययोः प्रयोगे, हैहयोः नाम एतयोः एव, कयोः? हैहयोः नाम हैहे इति शब्दस्य है च हे च, अत्र समाहार तत्र इतरेतरयोगद्वन्द्वश्चेत् तर्हि हैहे इति शब्दात् द्विवचने हैहयोः इति भवति, षष्ठीविभक्तेः द्विवचने। तयोः प्रयोग नाम हैहे इत्यनयोः प्रयोगे सति हैहयोः प्लुतः स्यात्। नाम वाक्ये यदि सम्बोधनपरतया अनयोः अव्यययोः अथवा अनयोः कस्यचित् एकस्य अव्ययस्य कस्मिंश्चित् वाक्ये प्रयोगः यदि वर्तते, तर्हि तस्य अव्ययस्य नाम है इत्यस्य अथवा हे इति प्रयुक्तं वर्तते, तर्हि हे इत्यस्य एव प्लुतः भवति इति। मम पुस्तके प्लुतः इति लृ इति वर्णः जातः अस्ति तत्र, तद् उकारं तस्य कुर्वन्तु यदि भवतामपि सः दोषः वर्तते। यदि नास्ति तर्हि तु क्लेशो नास्ति, व्याख्यायां कथयन्नस्मि। समीचीनं। कथयति, पूर्वसूत्रं किं? दूराद्धूते च इति। पूर्वसूत्रेण गुरोरनृतः इत्यनेन च, अष्टाध्यायीं यदि पश्यन्ति भवन्तः, तत्र हैहे प्रयोगे हैहयोः इत्यस्मात् पूर्वं किं सूत्रम्? अधुनैव यत् पठितं, किं? दूराद्धूते च इति। अग्रे किं कथयति व्याख्याता? गुरोरनृतः इत्यनेन च, इतः अग्रिमं सूत्रं भवति साक्षात्। कस्मात् अग्रिमं? हैहे प्रयोगे हैहयोः इत्यस्मात् अग्रिमं। कथं तत् समग्रं सूत्रं भवति? अग्रिमेव पृष्ठे भवन्तः द्रष्टुं शक्नुवन्ति। गुरोरनृतो नन्त्यस्याप्यैकैकस्य प्राचाम् इति कथयति। इत्यनेन च सिद्धे, केन? गुरोरनृतः इत्यनेन च सिद्धे। किमर्थम् इदं? नाम इदं सूत्रं कुतः? दूराद्धूते च इत्यनेनापि सिद्धिः भवितुमर्हति। अपि च गुरोरनृतोऽनन्त्यस्याप्यैकैकस्य प्राचामिति अनन्तरं यत् सूत्रं पठिष्यते अस्माभिः, तेनापि अत्र प्लुतविधानं सिद्ध्यति। एवं खलु? यतः सूत्रार्थं पश्यन्तु, कस्य? हैहे प्रयोगे हैहयोः इत्यस्य किं कथयति? एतयोः नाम कयोः? हैहयोः नाम है इत्यस्य हे इत्यस्य च प्रयोगे दूराद्धूते, गतसूत्रात् इदमनुवर्तते। किं? दूराद्धूते नाम दूरात् सम्बोधने सति यद्वाक्यं तत्र हैहयोः एव प्लुतः स्यात् इति उच्यते। तर्हि एतत् कार्यं दूराद्धूते च इत्यनेनापि वक्तुं शक्यते, गुरोरनृतोऽनन्त्यस्यापि इत्यनेनापि वक्तुं शक्यते। तर्हि किमर्थमिदं सूत्रम् इति आशङ्क्य, नाम एतादृशीं शङ्कां कृत्वा
व्याचष्टे व्याचष्टे नाम व्याख्याति नाम सूत्रार्थं करोति सूत्रार्थम् इत्थं प्रतिपादयति किं हैहयोः एव तत्र एवकारः योजितः खलु मूले सूत्रार्थे पश्यन्तु यद्वाक्यं तत्र हैहयोः एव प्लुतः स्यात् इत्युक्तं खलु इति कथयति हैहयोः एव इति नियमार्थम् इति भावः नाम तस्मिन् वाक्ये यस्मिन् वाक्ये अनयोः प्रयोगः कृतः भवति तस्मिन् वाक्ये अन्येषां प्लुतविधानं न स्यात् परन्तु एतयोः किञ्चन यदि प्रयुक्तं वर्तते अव्ययं वाक्ये तर्हि तस्य एव प्लुतः स्यात् इति एतदर्थं तत्र इदं सूत्रम् आरब्धं सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति इति तत्र उच्यते नाम नियमलक्षणं किम् इति तत्र मूले पश्यन्तु उदाहरणं है राम राम हे इति तदुदाहरणद्वयमादाय एव व्याख्याता तत्र स्पष्टीकरणम् इतोपि कुर्वन् अस्ति तत्र पश्यन्तु किं कथयति इति तत्र व्याख्यानं द्रक्ष्यामः कथयति पाहि है राम पाहि है राम इति एकं वाक्यं लिखितवान् अग्रे कथयति पाहि हे राम नाम एतद् वाक्यद्वयं क्रमशः प्रदत्तम् एतेन तत्र प्रथमे वाक्ये है इत्यस्य प्लुतः दृश्यते इत्यत्र विद्यमानस्य ऐ इत्यस्य है इत्यस्मिन्नपि ऐ इत्यस्य अचश्च इति परिभाषया प्लुतः दृश्यते द्वितीयवाक्ये पाहि हे राम इत्यत्र हकारात् परतः यः एकारः तस्य प्लुतः दृश्यते कथयति इत्यत्र हैहयोः एव प्लुतः नाम है अपि च हे इत्यनयोः एव प्लुतः न तु गुरोरनृतोऽनन्त्यस्यापि एकैकस्य प्राचाम् इति कथयति इति अन्त्यस्यापि एतत् न तु गुरोरनृतो इति अन्यस्यापि इति अन्त्यस्य न अन्यस्यापि इति नाम गुरोरनृतोऽनन्त्यस्यापि इत्यनेन तु पाहि है राम इत्यादिषु है इत्यत्र यः ऐकारः तद्विहाय अन्यस्यापि कस्यचित् वाक्ये अन्यस्यापि कस्यचित् तत्र प्लुतः प्राप्यमाणः अस्ति तच्च कथं प्राप्यमाणः अस्ति केन गुरोरनृतो इत्यादि पठिष्यमाणेन सूत्रेण तत्तु गुरोरनृतो इति सूत्रपठनानन्तरमेव ज्ञास्यते अतः तत्सूत्रम् अवगत्य पुनः एतां पङ्क्तिं पश्यन् चेत् तर्हि इतोपि स्पष्टता भवति कथं तेन अत्र है इत्यत्र नाम पाहि है राम इत्यत्र पाहि हे राम इत्यत्र ऐ ए क्रमशः ऐ ए इत्यनयोः तत्र अपेक्षया अन्यस्यापि पुलुतविधानं कथं प्राप्यमाणं भवति इति तत्सूत्रं पठित्वैव ज्ञास्यते तन्माभूत् एतदर्थमेव तत्र उच्यते हैहयोः एव अतः उक्तं खलु नाम हैहयोः एव इति प्लुतः हैहयोः इत्यनेन लभ्यते नाम तत्र सूत्रे हैहयोः इति यत् प्रयुक्तं तेन अयं तयोः एव प्लुतः भवति इति एतादृशी निश्चितिः अथवा एतादृशः अर्थः तेन लभ्यते इत्यर्थः समीचीनम् अग्रे कथयति प्रयोगग्रहणाभावे नाम सूत्रे प्रयोगे प्रयोगग्रहणं कृतं खलु हैहे प्रयोगे हैहयोः का वा अपेक्षा प्रयोगग्रहणस्य साक्षादुच्यतां हैहयोः प्लुतः भवति इत्येव उच्यतां प्रयोगग्रहणमिति पृथक्तया कुतः कृतं तद्विषये कथयति प्रयोगग्रहणाभावे वाक्यस्य टेः इत्यधिकारात्
वाक्यस्य टे प्लुतो उदात्तः इति अधिकारः खलु आयाति। रामहै इत्यत्र एव स्यात् नाम एवं रीत्या नाम वाक्यस्य टेः प्लुतो उदात्तः नाम वाक्यस्य अन्तिमं यद् वर्तते तस्य टेः एव उदात्तः स्यात्। अतः प्रयोगग्रहणं तेन नाम तेन हैराम इत्यत्र न स्यात्। कुतः? यतः अत्र वाक्यस्य अन्ते सम्बोधनवचनं नास्ति। है इति हैराम इत्यत्र पूर्वम् अस्ति। अथ प्रयोगग्रहणसामर्थ्यात् है इति वाक्यस्य अन्ते नास्ति चेदपि पूर्वमेव अस्ति चेदपि तस्य प्लुतः भवति, यथा मूले लिखितमेव अस्ति हैराम कथयति। ततश्च अनन्त्ययोरपि तयोः प्लुतो भवति। नाम तयोः कयोः? हैहयोः नाम एतद्वयं यदा वाक्यस्य अन्ते नापि भवति, नाम इदं नापेक्षितं यद् राम है इत्येव अपेक्षितम् अथवा राम हे इत्येव अपेक्षितं न। एतौ द्वौ अव्ययशब्दौ अनन्त्ययौ अपि यदा भवतः नाम अन्ते न भवतः तदापि अनयोः प्लुतः भवितुम् अर्हति। यथा है राम अथवा हे राम एतदर्थं तत्र प्रयोगग्रहणं कृतं वर्तते, अतिरिक्तवचनं कृतं वर्तते। तेन अयं विषयः स्फुटः भवति। एतावान् विशेषः एतत् सूत्रगतः वर्तते। इतः अग्रे वयम् अग्रिमे पाठे पठिष्यामः। अधुना तावत् अत्रैव अस्य पाठस्य उपसंहरणं क्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च संज्ञाप्रकरणस्यास्य 56 पाठः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।